गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आनशृण्वन्ूतिभिस्सीदसादनम् यज्ञेन देवास्तानि धर्माणि प्रथमान्यासन् ते ह नाकं महिमानः स चन्तयत्र पूर्वे साध्यास्सन्ति देवाः ॐ राजाधिराजाय प्रसयसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वैश्रवनाया महाराजाय नमः ॐ स्वस्ति साम्राज्यं भौज्यं स्वाराज्यं वैराज्यं पारमेष्ठ्यं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यायी स्यात् सार्वभौमः सार्वायुष आन्तादा परार्धात् पृथिव्यै समुद्रपर्यन्ताया एकराळिति तदप्येष मरुतः परिवेष्टारो मरुत्तस्या वसन् गृहे आविक्षितस्य कामप्रेर्विश्वे देवाः सभासदैति